ॐ श्री गणेशाय नमः। श्री पंचमुखी वीर हनुमत् कवचम्। अस्य श्री पंचमुखी वीर हनुमत् कवच स्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः, गायत्री छन्दः, पञ्चमुख्यन्तर्गतः श्रीरामरूपी परमात्मा देवता, रां बीजां मम शक्तिः, चन्द्र इति कीलकं, पञ्चमुख्यन्तर्गत श्रीरामरूपी परमात्मा प्रसाद सिद्ध्यर्थे मम सर्वाभीष्टसिद्ध्यर्थे जपे विनियोगः। ध्यानं वन्दे वानरनारसिंह खगराट् क्रोडास्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाकुशादीन् फलान् खड्वाङ्गं फणिभूरुहं दशभुजं सर्वारिदर्पापहम्। ईश्वर उवाच। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी यत्कृतं देवदेवेशि ध्यानं हनुमतः परम्। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं द्रष्टाकरालवदनं भ्रुकुटीकुटिलेक्षणम् अन्यत्तु दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजज्वलितं भीषणं भयनाशनं पश्चिमं गारुडं वक्त्रं वज्रकुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृतं नमः। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं महोज्ज्वलं पातालसिद्धवेतालज्वररोगादिकृतं नमः। ऊर्ध्वं हयाननं घोरं दानवान्तकरं परम् एतत् पञ्चमुखं तस्य ध्यायतां भयङ्करम्। खड्गं त्रिशूलं खड्वाङ्गं पाशाङ्कुशसुपर्वतं मुष्टिद्रुमगदाविन्धिपालज्ञानेन संयुतम् एतान्यायुधजालानि धारयन्तं यजामहे। प्रेतासनोपविष्टं तु सर्वाभरणभूषितां दिव्यमालाम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवमनन्तं विश्वतोमुखं पञ्चाशमच्युतमनेकच विचित्रवीर्यं श्रीशङ्खचक्ररमणीयभुजाग्रदेशं पीताम्बरं मकुटकुण्डलनूपुराङ्गम् उद्योतितं कविवरं हृदि भावयामि। मर्कटेशमहोत्साह सर्वशोकविनाशका शत्रून् संहर मां रक्षा श्रियं दापय मे प्रभु। हरिमर्कट मर्कट मन्त्रमिमं परिलिख्यति लिख्यति भूमितले यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामकरः। ॐ हरिमर्कट महामर्कटाय ॐ वं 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 फट् फे फे स्वाहा। ॐ हरिमर्कट महामर्कटाय ॐ घं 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 फट् फे फे स्वाहा। ॐ हरिमर्कट महामर्कटाय खें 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 फट् फे फे मारणाय स्वाहा। ॐ हरिमर्कट मर्कटाय ॐ ठां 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 फट् फे स्तंभनाय स्वाहा। ॐ हरिमर्कट मर्कटाय ॐ ॐ ॐ ॐ ॐ ॐ फट् फे फे आकर्षणसत्त्वकाय स्वाहा। ॐ हरिमर्कट मर्कट मन्त्रमिदं परिलिख्यति लिख्यति भूमितले। यदि नश्यति नश्यति वामकरे परिमुञ्चति मुञ्चति शृङ्खलिका। ॐ नमो भगवते पञ्चवदनाय पूर्वे कपिमुखाय श्रीवीरहनुमते। ॐ टां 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 सकलशत्रुसंहराय हुं फट् फे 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 स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणे करालवदन श्रीनृसिंहमुखाय श्रीवीरहनुमते। ॐ हं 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 सकलभूतप्रेतदमनाय महाबलाय हुं फट् फे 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 स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिमे करुणमुखाय श्रीवीरहनुमते। ॐ मं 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 महारुद्राय सकलरोगविषपरिहाराय हुं फट् फे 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 स्वाहा। ॐ नमो भगवते पञ्चवदनाय उत्तरे आदिवराहमुखाय श्रीवीरहनुमते। ॐ लं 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 लक्ष्मणप्राणदात्रे लङ्कापुरीदाहनाय सकलसम्पत्कराय पुत्रपौत्रादिविवृद्धिकराय ॐ नमः स्वाहा। ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखस्थितहयग्रीवमुखाय श्रीवीरहनुमते। ॐ रुं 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 रुद्रमूर्तये सकललोकवशीकराय वेदविद्यास्वरूपिणे ॐ नमः स्वाहा। य इदं कवचं नित्यं प्रपठेत् प्रयतो नरः एकवारं पठेत् नित्यं सर्वशत्रुविनाशनं द्विवारं तु पठेत् नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं यः पठेत् नित्यं सर्वसम्पत्करं शुभं चतुर्वारं पठेत् नित्यं सर्वरोगनिवारणं पञ्चवारं पठेत् नित्यं सर्वशत्रुवशीकरं षड्वारं तु पठेत् नित्यं सर्वदेववशीकरं सप्तवारं पठेत् नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठेत् नित्यमिष्टकामार्थसिद्धिदं नववारं सप्तकेन सर्वराज्यवशीकरं दशवारं त प्रजपेत् त्रैलोक्यज्ञानदर्शनम् एकादशं जपित्वा तु सर्वसिद्धिकरं नृणां त्रिसप्तनववारं च राजभोगं च सम्भवेत् द्विसप्तदशवारं तु त्रैलोक्यज्ञानदर्शनं दशैकवारं पठनादिदं मन्त्रत्रिसप्तकं स्वजनैस्तु समायुक्तैस्त्रैलोक्यविजयी भवेत् कवचस्मरणाद्देवा महाफलमवाप्नुयात्। चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वै कटिसूत्रयुक्तवसनं यज्ञोपवीतं शुभं हस्ताभ्यामवलम्बिताञ्जलिपुटं हारावलिं कुण्डलं बिभ्रद्दीर्घशिखाप्रसन्नवदनं वन्द्याञ्जनेयं भजे। ईश्वर उवाच। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी यत्कृतं देवदेवेशि ध्यानं हनुमतः परम्। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दृष्टाकरालवदनं भ्रुकुटीकुटिलेक्षणम् अन्यत्तु दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजज्वलितं भीषणं भयनाशनं पश्चिमं गारुडं वक्त्रं वज्रकुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृतं नमः। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं महोज्ज्वलं पातालसिद्धवेतालज्वररोगादिकृतं नमः। ऊर्ध्वं हयाननं घोरं दानवान्तकरं परम्। एतत् पञ्चमुखं तस्य ध्यायतां भयङ्करम्। खड्गं त्रिशूलं खड्वाङ्गं पाशाङ्कुशसुपर्वतं मुष्टिद्रुमगदाविन्धिपालज्ञानेन संयुतम्। एतान्यायुधजालानि धारयन्तं यजामहे। प्रेतासनोपविष्टं तु सर्वाभरणभूषितां दिव्यमालाम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवमनन्तं विश्वतोमुखं पञ्चाशमच्युतमनेकच विचित्रवीर्यं श्रीशङ्खचक्ररमणीयभुजाग्रदेशं पीताम्बरं मकुटकुण्डलनूपुराङ्गम् उद्योतितं कविवरं हृदि भावयामि। मर्कटेशमहोत्साह सर्वशोकविनाशका शत्रून् संहर मां रक्षा श्रियं दापय मे प्रभु। हरिमर्कट मर्कट मन्त्रमिमं परिलिख्यति लिख्यति भूमितले यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामकरः। ॐ हरिमर्कट महामर्कटाय ॐ वं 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 फट् फे फे स्वाहा। ॐ हरिमर्कट महामर्कटाय ॐ घं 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 फट् फे फे स्वाहा। ॐ हरिमर्कट महामर्कटाय खें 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 फट् फे फे मारणाय स्वाहा। ॐ हरिमर्कट मर्कटाय ॐ ठां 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 फट् फे स्तंभनाय स्वाहा। ॐ हरिमर्कट मर्कटाय ॐ ॐ ॐ ॐ ॐ ॐ फट् फे फे आकर्षणसत्त्वकाय स्वाहा। ॐ हरिमर्कट मर्कट मन्त्रमिदं परिलिख्यति लिख्यति भूमितले यदि नश्यति नश्यति वामकरे परिमुञ्चति मुञ्चति शृङ्खलिका। ॐ नमो भगवते पञ्चवदनाय पूर्वे कपिमुखाय श्रीवीरहनुमते ॐ टां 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 सकलशत्रुसंहराय हुं फट् फे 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 स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणे करालवदन श्रीनृसिंहमुखाय श्रीवीरहनुमते ॐ हं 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 सकलभूतप्रेतदमनाय महाबलाय हुं फट् फे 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 स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिमे करुणमुखाय श्रीवीरहनुमते ॐ मं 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 महारुद्राय सकलरोगविषपरिहाराय हुं फट् फे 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 स्वाहा। ॐ नमो भगवते पञ्चवदनाय उत्तरे आदिवराहमुखाय श्रीवीरहनुमते ॐ लं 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 लक्ष्मणप्राणदात्रे लङ्कापुरीदाहनाय सकलसम्पत्कराय पुत्रपौत्रादिविवृद्धिकराय ॐ नमः स्वाहा। ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखस्थितहयग्रीवमुखाय श्रीवीरहनुमते ॐ रुं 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 रुद्रमूर्तये सकललोकवशीकराय वेदविद्यास्वरूपिणे ॐ नमः स्वाहा। य इदं कवचं नित्यं प्रपठेत् प्रयतो नरः एकवारं पठेत् नित्यं सर्वशत्रुविनाशनं द्विवारं तु पठेत् नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं यः पठेत् नित्यं सर्वसम्पत्करं शुभं चतुर्वारं पठेत् नित्यं सर्वरोगनिवारणं पञ्चवारं पठेत् नित्यं सर्वशत्रुवशीकरं षड्वारं तु पठेत् नित्यं सर्वदेववशीकरं। सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम्। अष्टवारं पठे नित्यमिष्टकामार्थसिद्धिदं। नववारं सप्तकेन सर्वराज्यवशीकरं। दशवारं त प्रजपेत् त्रैलोक्यज्ञानदर्शनम्। एकादशं जपित्वा तु सर्वसिद्धिकरं नृणां। त्रिसप्तनववारं च राजभोगं च सम्भवेत्। द्विसप्तदशवारं तु त्रैलोक्यज्ञानदर्शनं। दशैकवारं पठनादिदं मन्त्रत्रिसप्तकं। स्वजनैस्तु समायुक्तैस्त्रैलोक्यविजयी भवेत्। कवचस्मरणाद्देवा महाफलमवाप्नुयात्। चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वै कटिसूत्रयुक्तवसनं यज्ञोपवीतं शुभं। हस्ताभ्यामवलम्बिताञ्जलिपुटं हारावलिं कुण्डलं बिभ्रद्दीर्घशिखाप्रसन्नवदनं वन्द्याञ्जनेयं भजे। ईश्वर उवाच। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी। यत्कृतं देवदेवेशि ध्यानं हनुमतः परम्। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं। पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दृष्टाकरालवदनं भ्रुकुटीकुटिलेक्षणम्। अन्यत्तु दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजज्वलितं भीषणं भयनाशनं। पश्चिमं गारुडं वक्त्रं वज्रकुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृतं नमः। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं महोज्ज्वलं पातालसिद्धवेतालज्वररोगादिकृतं नमः। ऊर्ध्वं हयाननं घोरं दानवान्तकरं परम्। एतत्पञ्चमुखं तस्य ध्यायतामभयङ्करम्। खड्गं त्रिशूलं खड्वाङ्गं पाशाङ्कुशसुपर्वतं मुष्टिद्रुमगदाविन्धिपालज्ञानेन संयुतम्। एतान्यायुधजालानि धारयन्तं यजामहे। प्रेतासनोपविष्टं तु सर्वाभरणभूषितां दिव्यमालाम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवमनन्तं विश्वतोमुखं पञ्चाशमच्युतमनेकच विचित्रवीर्यं श्रीशङ्खचक्ररमणीयभुजाग्रदेशं पीताम्बरं मकुटकुण्डलनूपुराङ्गम् उद्योतितं कविवरं हृदि भावयामि। मर्कटेशमहोत्साह सर्वशोकविनाशका शत्रून् संहर मां रक्षा श्रियं दापय मे प्रभु। हरिमर्कट मर्कट मन्त्रमिमं परिलिख्यति लिख्यति भूमितले। यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामकरः। ॐ हरिमर्कट महामर्कटाय ॐ वं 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 फट् फे फे स्वाहा। ॐ हरिमर्कट महामर्कटाय ॐ घं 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 फट् फे फे स्वाहा। ॐ हरिमर्कट महामर्कटाय खें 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 फट् फे फे मारणाय स्वाहा। ॐ हरिमर्कट मर्कटाय ॐ ठां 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 फट् फे स्तंभनाय स्वाहा। ॐ हरिमर्कट मर्कटाय ॐ ॐ ॐ ॐ ॐ ॐ फट् फे फे आकर्षणसत्त्वकाय स्वाहा। ॐ हरिमर्कट मर्कट मन्त्रमिदं परिलिख्यति लिख्यति भूमितले। यदि नश्यति नश्यति वामकरे परिमुञ्चति मुञ्चति शृङ्खलिका। ॐ नमो भगवते पञ्चवदनाय पूर्वे कपिमुखाय श्रीवीरहनुमते। ॐ टां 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 सकलशत्रुसंहराय हुं फट् फे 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 स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणे करालवदन श्रीनृसिंहमुखाय श्रीवीरहनुमते। ॐ हं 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 सकलभूतप्रेतदमनाय महाबलाय हुं फट् फे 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 स्वाहा। ॐ नमो भगवते पंचवदनाय पश्चिमे करुणमुखाय श्रीवीरहनुमते। ॐ मं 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 महारुद्राय सकलरोगविषपरिहाराय हुं फट् फे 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 स्वाहा। ॐ नमो भगवते पंचवदनाय उत्तरे आदिवराहमुखाय श्रीवीरहनुमते। ॐ लं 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 लक्ष्मणप्राणदात्रे लङ्कापुरीदाहनाय सकलसम्पत्कराय पुत्रपौत्रादिविवृद्धिकराय ॐ नमः स्वाहा। ॐ नमो भगवते पंचवदनाय ऊर्ध्वमुखस्थितहयग्रीवमुखाय श्रीवीरहनुमते। ॐ रुं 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 रुद्रमूर्तये सकललोकवशीकराय वेदविद्यास्वरूपिणे ॐ नमः स्वाहा। य इदं कवचं नित्यं प्रपठेत् प्रयतो नरः एकवारं पठेत् नित्यं सर्वशत्रुविनाशनं द्विवारं तु पठेत् नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं यः पठेत् नित्यं सर्वसम्पत्करं शुभं चतुर्वारं पठेत् नित्यं सर्वरोगनिवारणं पञ्चवारं पठेत् नित्यं सर्वशत्रुवशीकरं षड्वारं तु पठेत् नित्यं सर्वदेववशीकरं सप्तवारं पठेत् नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठेत् नित्यमिष्टकामार्थसिद्धिदं नववारं सप्तकेन सर्वराज्यवशीकरं दशवारं त प्रजपेत् त्रैलोक्यज्ञानदर्शनम् एकादशं जपित्वा तु सर्वसिद्धिकरं नृणां त्रिसप्तनववारं च राजभोगं च सम्भवेत् द्विसप्तदशवारं तु त्रैलोक्यज्ञानदर्शनं दशैकवारं पठनादिदं मन्त्रत्रिसप्तकं स्वजनैस्तु समायुक्तैस्त्रैलोक्यविजयी भवेत् कवचस्मरणाद्देवा महाफलमवाप्नुयात्। चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वै कटिसूत्रयुक्तवसनं यज्ञोपवीतं शुभं हस्ताभ्यामवलम्बिताञ्जलिपुटं हारावलिं कुण्डलं बिभ्रद्दीर्घशिखाप्रसन्नवदनं वन्द्याञ्जनेयं भजे। ईश्वर उवाच। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी यत्कृतं देवदेवेशि ध्यानं हनुमतः परम्। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दृष्टाकरालवदनं भ्रुकुटीकुटिलेक्षणम् अन्यत्तु दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजज्वलितं भीषणं भयनाशनं पश्चिमं गारुडं वक्त्रं वज्रकुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृतं नमः। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं महोज्ज्वलं पातालसिद्धवेतालज्वररोगादिकृतं नमः। ऊर्ध्वं हयाननं घोरं दानवान्तकरं परम्। एतत्पञ्चमुखं तस्य ध्यायतामभयङ्करम्। खड्गं त्रिशूलं खड्वाङ्गं पाशाङ्कुशसुपर्वतं मुष्टिद्रुमगदाविन्धिपालज्ञानेन संयुतम्। एतान्यायुधजालानि धारयन्तं यजामहे। प्रेतासनोपविष्टं तु सर्वाभरणभूषितां दिव्यमालाम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवमनन्तं विश्वतोमुखं पञ्चाशमच्युतमनेकच विचित्रवीर्यं श्रीशङ्खचक्ररमणीयभुजाग्रदेशं पीताम्बरं मकुटकुण्डलनूपुराङ्गम् उद्योतितं कविवरं हृदि भावयामि। मर्कटेशमहोत्साह सर्वशोकविनाशका शत्रून् संहर मां रक्षा श्रियं दापय मे प्रभु। हरिमर्कट मर्कट मन्त्रमिमं परिलिख्यति लिख्यति भूमितले यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामकरः। ॐ हरिमर्कट महामर्कटाय ॐ वं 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 फट् फे फे स्वाहा। ॐ हरिमर्कट महामर्कटाय ॐ घं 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 फट् फे फे स्वाहा। ॐ हरिमर्कट महामर्कटाय खें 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 फट् फे फे मारणाय स्वाहा। ॐ हरिमर्कट मर्कटाय ॐ ठां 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 फट् फे स्तंभनाय स्वाहा। ॐ हरिमर्कट मर्कटाय ॐ ॐ ॐ ॐ ॐ ॐ फट् फे फे आकर्षणसत्त्वकाय स्वाहा। ॐ हरिमर्कट मर्कट मन्त्रमिदं परिलिख्यति लिख्यति भूमितले यदि नश्यति नश्यति वामकरे परिमुञ्चति मुञ्चति शृङ्खलिका। ॐ नमो भगवते पञ्चवदनाय पूर्वे कपिमुखाय श्रीवीरहनुमते ॐ टां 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 सकलशत्रुसंहराय हुं फट् फे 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 स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणे करालवदन श्रीनृसिंहमुखाय श्रीवीरहनुमते ॐ हं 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 सकलभूतप्रेतदमनाय महाबलाय हुं फट् फे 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 स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिमे करुणमुखाय श्रीवीरहनुमते ॐ मं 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 महारुद्राय सकलरोगविषपरिहाराय हुं फट् फे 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 स्वाहा। ॐ नमो भगवते पञ्चवदनाय उत्तरे आदिवराहमुखाय श्रीवीरहनुमते ॐ लं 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 लक्ष्मणप्राणदात्रे लङ्कापुरीदाहनाय सकलसम्पत्कराय पुत्रपौत्रादिविवृद्धिकराय ॐ नमः स्वाहा। ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखस्थितहयग्रीवमुखाय श्रीवीरहनुमते ॐ रुं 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 रुद्रमूर्तये सकललोकवशीकराय वेदविद्यास्वरूपिणे ॐ नमः स्वाहा। य इदं कवचं नित्यं प्रपठेत् प्रयतो नरः एकवारं पठेत् नित्यं सर्वशत्रुविनाशनं द्विवारं तु पठेत् नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं यः पठेत् नित्यं सर्वसम्पत्करं शुभं चतुर्वारं पठेत् नित्यं सर्वरोगनिवारणं पञ्चवारं पठेत् नित्यं सर्वशत्रुवशीकरं षड्वारं तु पठेत् नित्यं सर्वदेववशीकरं सप्तवारं पठेत् नित्यं सर्वसौभाग्यदायकम्। अष्टवारं पठे नित्यमिष्टकामार्थसिद्धिदं। नववारं सप्तकेन सर्वराज्यवशीकरं। दशवारं त प्रजपेत् त्रैलोक्यज्ञानदर्शनम्। एकादशं च पीत्वा तु सर्वसिद्धिकरं नृणां। त्रिसप्तनववारं च राजभोगं च सम्भवेत्। द्विसप्तदशवारं तु त्रैलोक्यज्ञानदर्शनं। दशैकवारं पठनादिदं मन्त्रत्रिसप्तकं। स्वजनैस्तु समायुक्तैस्त्रैलोक्यविजयी भवेत्। कवचस्मरणाद्देवा महाफलमवाप्नुयात्। चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं। नाभ्यां वै कटिसूत्रयुक्तवसनं यज्ञोपवीतं शुभं। हस्ताभ्यामवलम्बिताञ्जलिपुटं हारावलिं कुण्डलं। बिभ्रद्दीर्घशिखाप्रसन्नवदनं वन्द्याञ्जनेयं भजे। ईश्वर उवाच। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी। यत्कृतं देवदेवेशि ध्यानं हनुमतः परम्। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं। बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं। पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं। द्रष्टाकरालवदनं भ्रुकुटीकुटिलेक्षणम्। अन्यत्तु दक्षिणं वक्त्रं नारसिंहं महाद्भुतम्। अत्युग्रतेजज्वलितं भीषणं भयनाशनं। पश्चिमं गारुडं वक्त्रं वज्रकुण्डं महाबलं। सर्वनागप्रशमनं विषभूतादिकृतं नमः। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं महोज्ज्वलं। पातालसिद्धवेतालज्वररोगादिकृतं नमः। ऊर्ध्वं हयाननं घोरं दानवान्तकरं परम्। एतत्पञ्चमुखं तस्य ध्यायतामभयङ्करम्। खड्गं त्रिशूलं खड्वाङ्गं पाशाङ्कुशसुपर्वतं। मुष्टिद्रुमगदाविन्धिपालज्ञानेन संयुतम्। एतान्यायुधजालानि धारयन्तं यजामहे। प्रेतासनोपविष्टं तु सर्वाभरणभूषितां। दिव्यमालाम्बरधरं दिव्यगन्धानुलेपनं। सर्वाश्चर्यमयं देवमनन्तं विश्वतोमुखं। पञ्चाशमच्युतमनेकच विचित्रवीर्यं। श्रीशङ्खचक्ररमणीयभुजाग्रदेशं। पीताम्बरं मकुटकुण्डलनूपुराङ्गं। उद्योतितं कविवरं हृदि भावयामि। मर्कटेशमहोत्साह सर्वशोकविनाशका। शत्रून् संहर मां रक्ष श्रियं दापय मे प्रभु। हरिमर्कट मर्कट मन्त्रमिमं परिलिख्यति लिख्यति भूमितले। यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामकरः। ॐ हरिमर्कट महामर्कटाय। ॐ वं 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 फट् फे फे स्वाहा। ॐ हरिमर्कट महामर्कटाय। ॐ घं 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 फट् फे फे स्वाहा। ॐ हरिमर्कट महामर्कटाय। खें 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 फट् फे फे मारणाय स्वाहा। ॐ हरिमर्कट मर्कटाय। ॐ ठां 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 फट् फे स्तंभनाय स्वाहा। ॐ हरिमर्कट मर्कटाय। ॐ ॐ ॐ ॐ ॐ ॐ फट् फे फे आकर्षणसत्त्वकाय स्वाहा। ॐ हरिमर्कट मर्कट मन्त्रमिदं परिलिख्यति लिख्यति भूमितले। यदि नश्यति नश्यति वामकरे परिमुञ्चति मुञ्चति शृङ्खलिका। ॐ नमो भगवते पंचवदनाय पूर्वे कपिमुखाय श्रीवीरहनुमते। ॐ टां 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 सकलशत्रुसंहराय हुं फट् फे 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 स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणे करालवदन श्रीनृसिंहमुखाय श्रीवीरहनुमते ॐ हं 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 सकलभूतप्रेतदमनाय महाबलाय हुं फट् फे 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 स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिमे करुणमुखाय श्रीवीरहनुमते ॐ मं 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 महारुद्राय सकलरोगविषपरिहाराय हुं फट् फे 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 स्वाहा। ॐ नमो भगवते पञ्चवदनाय उत्तरे आदिवराहमुखाय श्रीवीरहनुमते ॐ लं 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 लक्ष्मणप्राणदात्रे लङ्कापुरीदाहनाय सकलसम्पत्कराय पुत्रपौत्रादिविवृद्धिकराय ॐ नमः स्वाहा। ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखस्थितहयग्रीवमुखाय श्रीवीरहनुमते ॐ रुं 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 रुद्रमूर्तये सकललोकवशीकराय वेदविद्यास्वरूपिणे ॐ नमः स्वाहा। य इदं कवचं नित्यं प्रपठेत् प्रयतो नरः एकवारं पठेत् नित्यं सर्वशत्रुविनाशनं द्विवारं तु पठेत् नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं यः पठेत् नित्यं सर्वसम्पत्करं शुभं चतुर्वारं पठेत् नित्यं सर्वरोगनिवारणं पञ्चवारं पठेत् नित्यं सर्वशत्रुवशीकरं षड्वारं तु पठेत् नित्यं सर्वदेववशीकरं सप्तवारं पठेत् नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठेत् नित्यमिष्टकामार्थसिद्धिदं नववारं सप्तकेन सर्वराज्यवशीकरं दशवारं तप्रजपेत् त्रैलोक्यज्ञानदर्शनम् एकादशं जपित्वा तु सर्वसिद्धिकरं नृणां त्रिसप्तनववारं च राजभोगं च सम्भवेत् द्विसप्तदशवारं तु त्रैलोक्यज्ञानदर्शनं दशैकवारं पठनादिदं मन्त्रत्रिसप्तकं स्वजनैस्तु समायुक्तैस्त्रैलोक्यविजयी भवेत् कवचस्मरणाद्देवा महाफलमवाप्नुयात्। चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वै कटिसूत्रयुक्तवसनं यज्ञोपवीतं शुभं हस्ताभ्यामवलम्बिताञ्जलिपुटं हारावलिं कुण्डलं बिभ्रद्दीर्घशिखाप्रसन्नवदनं वन्द्याञ्जनेयं भजे। ईश्वर उवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी यत्कृतं देवदेवेशि ध्यानं हनुमतः परम्। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं द्रष्टाकरालवदनं भ्रुकुटीकुटिलेक्षणम् अन्यत्तु दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजज्वलितं भीषणं भयनाशनं पश्चिमं गारुडं वक्त्रं वज्रकुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृतं नमः। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं महोज्ज्वलं पातालसिद्धवेतालज्वररोगादिकृतं नमः। ऊर्ध्वं हयाननं घोरं दानवान्तकरं परम् एतत्पञ्चमुखं तस्य ध्यायतामभयङ्करम्। खड्गं त्रिशूलं खड्वाङ्गं पाशाङ्कुशसुपर्वतं मुष्टिद्रुम गदा विन्धि पालज्ञानेन संयुतम्। एतान्यायुधजालानि धारयन्तं यजामहे। प्रेतासनोपविष्टं तु सर्वाभरणभूषितां दिव्यमालाम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवमनन्तं विश्वतोमुखं पञ्चाशमच्युतमनेकच विचित्रवीर्यं श्रीशङ्खचक्ररमणीयभुजाग्रदेशं पीताम्बरं मकुटकुण्डलनूपुराङ्गम् उद्योतितं कविवरं हृदि भावयामि। मर्कटेशमहोत्साह सर्वशोकविनाशका शत्रून् संहर मां रक्षा श्रियं दापय मे प्रभु। हरिमर्कट मर्कट मन्त्रमिमं परिलिख्यति लिख्यति भूमितले यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामकरः। ॐ हरिमर्कट महामर्कटाय ॐ वं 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 फट् फे फे स्वाहा। ॐ हरिमर्कट महामर्कटाय ॐ घं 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 फट् फे फे स्वाहा। ॐ हरिमर्कट महामर्कटाय खें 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 फट् फे फे मारणाय स्वाहा। ॐ हरिमर्कट मर्कटाय ॐ ठां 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 फट् फे स्तंभनाय स्वाहा। ॐ हरिमर्कट मर्कटाय ॐ ॐ ॐ ॐ ॐ ॐ फट् फे फे आकर्षणसत्त्वकाय स्वाहा। ॐ हरिमर्कट मर्कट मन्त्रमिदं परिलिख्यति लिख्यति भूमितले यदि नश्यति नश्यति वामकरे परिमुञ्चति मुञ्चति शृङ्खलिका। ॐ नमो भगवते पञ्चवदनाय पूर्वे कपिमुखाय श्रीवीरहनुमते ॐ टां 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 सकलशत्रुसंहराय हुं फट् फे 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 स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणे करालवदन श्रीनृसिंहमुखाय श्रीवीरहनुमते ॐ हं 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 सकलभूतप्रेतदमनाय महाबलाय हुं फट् फे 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 स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिमे करुणमुखाय श्रीवीरहनुमते ॐ मं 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 महारुद्राय सकलरोगविषपरिहाराय हुं फट् फे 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 स्वाहा। ॐ नमो भगवते पञ्चवदनाय उत्तरे आदिवराहमुखाय श्रीवीरहनुमते ॐ लं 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 लक्ष्मणप्राणदात्रे लङ्कापुरीदाहनाय सकलसम्पत्कराय पुत्रपौत्रादिविवृद्धिकराय ॐ नमः स्वाहा। ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखस्थितहयग्रीवमुखाय श्रीवीरहनुमते ॐ रुं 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 रुद्रमूर्तये सकललोकवशीकराय वेदविद्यास्वरूपिणे ॐ नमः स्वाहा। य इदं कवचं नित्यं प्रपठेत् प्रयतो नरः एकवारं पठेत् नित्यं सर्वशत्रुविनाशनं द्विवारं तु पठेत् नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं यः पठेत् नित्यं सर्वसम्पत्करं शुभं चतुर्वारं पठेत् नित्यं सर्वरोगनिवारणं पञ्चवारं पठेत् नित्यं सर्वशत्रुवशीकरं षड्वारं तु पठेत् नित्यं सर्वदेववशीकरं सप्तवारं पठेत् नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठेत् नित्यमिष्टकामार्थसिद्धिदं नववारं सप्तकेन सर्वराज्यवशीकरं दशवारं तु प्रजपेत् त्रैलोक्यज्ञानदर्शनम्। एकादशं च पीत्वा तु सर्वसिद्धिकरं नृणां त्रिसप्तनववारं च राजभोगं च सम्भवेत्। द्विसप्तदशवारं तु त्रैलोक्यज्ञानदर्शनं दशैकवारं पठनादिदं मन्त्रत्रिसप्तकं स्वजनैस्तु समायुक्तैस्त्रैलोक्यविजयी भवेत्। कवचस्मरणाद्देवा महाफलमवाप्नुयात्। चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वैकटसूत्रयुक्तवसनं यज्ञोपवीतं शुभं हस्ताभ्यामवलम्बिताञ्जलिपुटं हारावलिं कुण्डलं बिभ्रद्दीर्घशिखाप्रसन्नवदनं वन्द्याञ्जनेयं भजे।